ॐ श्री गणेशाय नमः। अथ श्री आपदुद्धारक श्री हनुमते स्तोत्रम् विनियोगः। अस्य श्री हनुमते स्तोत्रमहामन्त्रस्य विभीषण ऋषिः, अनुष्टुप् छन्दः, हनुमान देवता, मम शत्रुमुख स्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु, मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्री हनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धि यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षा स्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहबन्धनाय भूतग्रहबन्धनाय प्रेतग्रहबन्धनाय पिशाचग्रहबन्धनाय शाकनी डाकनी ग्रहबन्धनाय काकनी कामिनी ग्रहबन्धनाय ब्रह्मग्रहबन्धनाय ब्रह्मराक्षसग्रहबन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रसादभञ्जन अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मी कुरु कुरु। हन हन हुं फट् स्वाहा। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवशनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीताभियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लभे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहवन्धनाय भूतग्रहवन्धनाय प्रेतग्रहवन्धनाय पिशाचग्रहवन्धनाय शाकनी डाकनी ग्रहवन्धनाय काकनी कामिनी ग्रहवन्धनाय ब्रह्मग्रहवन्धनाय ब्रह्मराक्षसग्रहवन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्धन सर्वमुखवन्धन राजमुखवन्धन नारीमुखवन्धन सभामुखवन्धन शत्रुमुखवन्धन सर्वमुखवन्धन लङ्काप्रसादभञ्जन अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मी कुरु कुरु। हन हन हुं फट् स्वाहा। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धि यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लभे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु। हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहवन्धनाय भूतग्रहवन्धनाय प्रेतग्रहवन्धनाय पिशाचग्रहवन्धनाय शाकनी डाकनी ग्रहवन्धनाय काकनी कामिनी ग्रहवन्धनाय ब्रह्मग्रहवन्धनाय ब्रह्मराक्षसग्रहवन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्धन सर्वमुखवन्धन राजमुखवन्धन नारीमुखवन्धन सभामुखवन्धन शत्रुमुखवन्धन सर्वमुखवन्धन लङ्काप्रसादभञ्जन अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मी कुरु कुरु। हन हन हुं फट् स्वाहा। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवशनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीताभियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लभे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहवन्धनाय भूतग्रहवन्धनाय प्रेतग्रहवन्धनाय पिशाचग्रहवन्धनाय शाकनी डाकनी ग्रहवन्धनाय काकनी कामिनी ग्रहवन्धनाय ब्रह्मग्रहवन्धनाय ब्रह्मराक्षसग्रहवन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्धन सर्वमुखवन्धन राजमुखवन्धन नारीमुखवन्धन सभामुखवन्धन शत्रुमुखवन्धन सर्वमुखवन्धन लङ्काप्रसादभञ्जन। अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धि यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लभे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहवन्धनाय भूतग्रहवन्धनाय प्रेतग्रहवन्धनाय पिशाचग्रहवन्धनाय शाकनी डाकनी ग्रहवन्धनाय काकनी कामिनी ग्रहवन्धनाय ब्रह्मग्रहवन्धनाय ब्रह्मराक्षसग्रहवन्धनाय चोरग्रहवन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्धन सर्वमुखवन्धन राजमुखवन्धन नारीमुखवन्धन सभामुखवन्धन शत्रुमुखवन्धन सर्वमुखवन्धन लङ्काप्रसादभञ्जन अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मी कुरु कुरु। हन हन हुं फट् स्वाहा। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवशनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीताभियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुताम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहवन्धनाय भूतग्रहवन्धनाय प्रेतग्रहवन्धनाय पिशाचग्रहवन्धनाय शाकनी डाकनी ग्रहवन्धनाय काकनी कामिनी ग्रहवन्धनाय ब्रह्मग्रहवन्धनाय ब्रह्मराक्षसग्रहवन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्धन सर्वमुखवन्धन राजमुखवन्धन नारीमुखवन्धन सभामुखवन्धन शत्रुमुखवन्धन सर्वमुखबन्धन लङ्काप्रसादभञ्जन अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रूं मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीताभियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुताम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविवल्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छवलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभा प्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रहवन्धनाय भूतग्रहवन्धनाय प्रेतग्रहवन्धनाय पिशाचग्रहवन्धनाय शाकनी डाकनी ग्रहवन्धनाय काकनी कामिनी ग्रहवन्धनाय ब्रह्मग्रहवन्धनाय ब्रह्मराक्षसग्रहवन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्धन सर्वमुखवन्धन राजमुखवन्धन नारीमुखवन्धन सभामुखवन्धन शत्रुमुखवन्धन सर्वमुखवन्धन लङ्काप्रसादभञ्जन अमुकं मे वशमानय। क्रीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय। श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा।